अथ 33 सर्गः। सोऽवतीर्यद्रुमात् तस्माद्विद्रुमप्रतिमाननः विनीतवेषः कृपणः प्रणिपत्योपसृत्य च तामब्रवीन्महातेजा हनूमान् मारुतात्मजः शिरस्यञ्जलिमाधाय सीताम् मधुरया गिरा कानुपद्मपलाशाक्षि क्लिष्टकौशेयवासिनी द्रुमस्य शाखामालम्ब्य तिष्ठसि त्वमनिन्दिते किमर्थम् तव नेत्राभ्याम् वारिस्रवदिशोकजम् पुण्डरीकपलाशाभ्याम् विप्रकीर्णमिवोदकम् सुराणामसुराणाम् च नागगन्धर्वरक्षसाम् यक्षाणाम् किन्नराणाम् च का त्वम् भवसि शोभने का त्वम् भवसि रुद्राणाम् मरुताम् वावरानने वसूनाम् वावरारोहे देवता प्रतिभासि मे किम् नु चन्द्रमसाहीना पतिता विबुधालयात् रोहिणी ज्योतिषाम् श्रेष्ठा श्रेष्ठा सर्वगुणाधिका कोपाद्वा यदि वा मोहात् भर्तारमसि ते क्षणे वसिष्ठम् कोपयित्वा त्वम् वासि कल्याण्यरुन्धती को नु पुत्रः पिता भ्राता भर्ता वा ते सुमध्यमे अस्माल्लोकादमुम् लोकम् गतम् त्वमनुशोचसि रोदनादति निःश्वासात् भूमिसंस्पर्शनादपि न त्वाम् देवीमहम् मन्ये राज्ञः संज्ञावधारणात् व्यञ्जनानि हि ते यानि लक्षणानि च लक्षये महिषी भूमिपालस्य राजकन्या च मे मता रावणेन जनस्थानात् बलात् प्रमथिता यदि सीता त्वमसि भद्रम् ते तन्ममाचक्ष्व पृच्छतः यथा हि तव वैदैन्यम् रूपम् चाप्यतिमानुषम् तपसा चान्वितो वेषस्त्वम् राममहिषी ध्रुवम् सा तस्य वचनम् श्रुत्वा रामकीर्तनहर्षिता उवाच वाक्यम् वैदेही हनूमन्तम् द्रुमाश्रितम् पृथिव्याम् राजसिंहानाम् मुख्यस्य विदितात्मनः स्नुषा दशरथस्याहम् शत्रुसैन्यप्रणाशिनः दुहिता जनकस्याहम् वैदेहस्य महात्मनः सीतेति नाम्ना चोक्ताहम् भार्या रामस्य धीमतः समाद्वादश तत्राहम् राघवस्य निवेशने भुञ्जानामानुषान् भोगान् सर्वकामसमृद्धिनी ततस्त्रयोदशे वर्षे राज्ये चेक्ष्वाकुनन्दनम् अभिषेचयितुम् राजा सोपाध्यायः प्रचक्रमे तस्मिन् सम्भ्रियमाणे तु राघवस्याभिषेचने कैकेयी नाम भर्तारमिदम् वचनमब्रवीत् न पिबेयम् न खादेयम् प्रत्यहम् मम भोजनम् एष मे जीवितस्यान्तो रामो यद्यभिषिच्यते यत्तदुक्तम् त्वया वाक्यम् प्रीत्या नृपतिसत्तमा तच्चेन्नपि तथम् कार्यम् वनम् गच्छतु राघवः स राजा सत्यवाग्देव्या वरदानमनुस्मरन् मुमोहवचनम् श्रुत्वा कैकेय्याः क्रूरमप्रियम् ततस्तम् स्थविरो राजा सत्यधर्मे व्यवस्थितः ज्येष्ठम् यशस्विनम् पुत्रम् रुदन् राज्यमयाचत स पितुर्वचनम् श्रीमानभिषेकात् परम् प्रियम् मनसा पूर्वमासाद्य वाचा प्रतिगृहीतवान् दद्यान्न प्रतिगृह्णीयात् सत्यम् ब्रूयान्न चानृतम् अपि जीवितहेतोर्हि रामः सत्यपराक्रमः स विहायोत्तरीयाणि महार्हाणि महायशाः विसृज्य मनसा राज्यम् जनन्यैमाम् समादिशत् साहम् तस्याग्रतस्तूर्णम् प्रस्थिता वनचारिणी न हि मे तेन हीनाया वासः स्वर्गेऽपि रोचते प्रागेव तु महाभागः सौमित्रिर्मित्रनन्दनः पूर्वजस्यानुयात्रार्थे कुशचीरैरलङ्कृतः ते वयम् भर्तुरादेशम् बहुमान्यदृढव्रताः
प्रविष्टा स्म पुरा दृष्टम् वनम् गम्भीरदर्शनम् वसतो दण्डकारण्ये तस्याहममितौजसः रक्षसापहृता भार्या रावणेन दुरात्मना 2 मासौ तेन मे कालो जीवितानुग्रहः कृतः ऊर्ध्वम् 2भ्याम् तु मासाभ्याम् ततस्त्यक्ष्यामि जीवितम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 33 सर्गः।